हरि ओम् सर्वेभ्यः भागवतरसरसिकेभ्यः सुप्रभातं नमांसि भूयांसि भगवतः परमपुरुषस्य परमात्मनः श्रीविष्णोः द्वाविंशति अवतारान् उक्त्वा सूतः किं कथयतीति अवताराय संख्येया हरेः सत्त्वनिधेर्द्विजाः यथा विदासिनः कुल्याः सरसः स्युः सहस्रशः सरसः स्युः सहस्रशः सूत उवाच हे सौनकादयो द्विजाः यथा विदासिनः सरसः सहस्रशः कुल्याः स्युः तथा हि सत्त्वनिधेः हरेः असङ्ख्येयाः अवताराः स्युः इति अर्थात् यथा एकसरोवरात् एकस्मात् सरोवरात् असङ्ख्यकुल्याः लघ्व्यनद्यः निरगच्छन्ति तथैव भगवतः परमपुरुषस्य हरेरपि असङ्ख्यावताराः भवन्ति कदाचित् ऋषीणां रूपे कदाचित् देवानां रूपे कदाचित् राजारूपे अथवा राज्ञां रूपे कदाचित् पशुपक्षिणां रूपे इति अनन्तो अनन्तनामासि इति गीताया वचः पोषयति मतं नमो नमः धन्यवादाः